पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्ति समन्वितम्। इदानीम् अद्य आरभ्य अस्माकं विषयः भिन्नः अस्ति। सर्वेभ्यः नमस्कारः। वर्गस्य आरम्भं कुर्मः। कारकम् इति अस्माकं विषयः। तत्र कारकवर्गे ये अत्र सन्ति सर्वेभ्यः स्वागतम्। कारकविवरणम् इति किञ्चित् एकं विशिष्टं प्रकरणम् अस्ति। तस्मात् तस्य विवरणम् इति किञ्चित् डिस्क्रिप्टिव् टैप् भवति। इदानीं यदा वयं पूर्वं पठितवन्तः शत्रुशानच् वा भवतु अथवा किं वदामः इदानीं सन्धिप्रकरणं पठितवन्तः, तस्य स्वभावः भिन्नः, तेषां वर्गाणां स्वभावः भिन्नः। अस्य वर्गस्य स्वभावः किञ्चन भिन्नः। एतद् कारकमिति किञ्चित् फिलोसॉफिकल पार्ट् अस्ति, इत्युक्ते डिस्क्रिप्टिव् वर्गाः भवन्ति। एवं प्रत्यक्षं तथा एवं न भवति, किञ्चित् भिन्नं भवति। तर्हि मम आदौ मम वर्गद्वयं सामान्यतः अधिकतया विवरणात्मकं भवति। विवरणात्मकम् एव करणीयं भवति मया। तदनन्तरं पुनः किञ्चित् उदाहरणात्मकं सूत्रात्मकं। तर्हि अत्र अहं मुख्यतः महाबलेश्वरभट्टस्य कारकम् इति पुस्तकमेव स्वीकरोमि। मुख्यतः मम आधारबिन्दुः तस्य आधारेणैव वयं पठामः। आनुषङ्गिकरूपेण तत्र यानि सूत्राणि आवश्यकानि पाणिनीयसूत्राणि कारकप्रकरणात् यत् सूत्राणि यानि सूत्राणि आवश्यकानि भवन्ति तानि सूत्राणि अपि अहं मध्ये मध्ये अहं भवतां पुरतः उपस्थापयामि इति मम वर्गस्य सामान्यतः स्वभावः भवति। कारकम् इति शब्दः अस्ति। कारकम् इति शब्दस्य व्युत्पत्तिं कृत्वा वयम् आरम्भं कुर्मः। किं नाम कारकम्? अनन्तरं कारके किं पठनीयम् अस्माभिः? एतादृशविषयाः अस्माभिः अद्यतन प्राथमिकः वर्गः। तर्हि वयम् अत्र पश्यामः। भवन्तः जानन्ति कारकम् इति वस्तुतः किं भवति? यदा वयं पश्यामः डुकृञ्यकरणे इति धातु, डुकृञ्यकरणे इति धातोः कृञ्यधातु इति कृ धातु इति अवशिष्यते। ततः निष्पन्नं रूपं भवति कारकमिति। तस्य कथं प्रक्रिया भवति इति उक्त्वा ततः वयम् अद्यतनवर्गस्य आरम्भं कुर्मः। अहं किञ्चित् अष्टाध्यायी.com इति उद्घाटनं कुर्वन् अस्मि। एकक्षणेन तद् उद्घाटितं भवति। अहं स्क्रीन् शेर् करिष्यामि। तत्र कृञ् धातु डुकृञ्यकरणे इति धातु अस्ति। भवन्तः जानन्ति डुकृञ्य इति धातु। तत्र किं भवति इत्युक्ते
कृञ्जकरणे इति धातुः अस्ति। पश्यतु, भवन्तः मम स्क्रीन् द्रष्टुं शक्नुवन्ति खलु? आं महोदय। किञ्चित् मम अत्र नेट् स्पीड् एतत् क्षम्यताम् एतत् न आगतम्, एकक्षणं। डुकृञ्जकरणे इति तनादिगणपठितधातुः। करोति कुरुतः कुर्वन्ति एतत् मूलधातुः अस्ति। डुकृञ्जकरणे इति धातुः अस्ति। भजगोविन्दम् इत्यत्र भवन्तः श्रुतवन्तः। एतत् भजगोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि रक्षति डुकृञ्जकरणे इति शङ्कराचार्यः। व्याकरणपठनेन अधिकलाभः नास्ति। गोविन्दं भज तर्हि अन्तिमकाले प्रयोजनं भवति इति। परन्तु अन्य सर्वं पठितुं व्याकरणम् आवश्यकम्, अन्यद् विना वेदान्तम् अवगन्तुं न शक्नोति। अस्तु नाम तर्हि अत्र कृ इति धातु, कृ धातोः तत्र किं भवति इति वदामि। कारकम् इति शब्दस्य व्युत्पत्तिं प्रथमं दर्शयामि, तदनन्तरं तस्मिन् विषये वयम् अग्रे चर्चां कुर्मः। कारकम् इत्यस्य पश्यतु, कृ धातु भवति। कृ धातोः तत्र डुकृञ्जकरणे इति धातु, तत्र डु इति लोपः भवति, अनन्तरं ञकारस्यापि लोपः भवति। मूलधातोः अन्य अनुबन्धानां लोपः भवति। तस्मात् किं भवति इत्युक्ते कृ इति धातु भवति। कृ धातोः तत्र एकः प्रत्ययः भवति। कः प्रत्ययः भवति? न नुल् इति एकः प्रत्ययः भवति, सफिक्स् भवति। कः प्रत्ययः? न वु ल इति भवति। इति एकः प्रत्ययः भवति। अर्थात् कृ प्लस् कृ इति धातु प्लस् किं भवति? कृ इति धातु, तदनन्तरं तत्र किं तत्र एवं ण्वल् प्रत्ययः। अत्र ण्वल् प्रत्यये पश्यतु, ण्वल् इति प्रत्ययः भवति चेदपि तस्य प्रत्ययस्य इतोपि अनुबन्धलोपः, नकारस्य लोपः भवति, लकारस्यापि लोपः भवति। एतत् सर्वम् अनुबन्धवर्णाः, इत्संज्ञकवर्णाः इति उच्यन्ते। व्याकरणे किञ्चित् अधिकम् अनन्तरं पठितुं शक्नुवन्ति। परन्तु अत्र न लुप्यते, ल लुप्यते। तर्हि किम् अवशिष्यते? वु इति अवशिष्यते। कृ वु इति अवशिष्यते। तदनन्तरं पुनः कृ वु इति अवशिष्टे सति तत्र किं भवति इत्युक्ते तत्र कृ इति भवति। तत्र कृ इति अनन्तरं तस्य वु इत्यस्य स्थाने वु इत्यस्य स्थाने एवम् एक आदेशः भवति। किम् आदेशः भवति? अक इति आदेशः भवति। युवोरनाकौ इति एकं सूत्रमस्ति। सो वु तः अक इति आदेशः भवति। आदेशः भवति। तर्हि इदानीं कृ अक अभवत्, कृ अक अभवत्। कृ अक इति स्थिते तत्र किं भवति इत्युक्ते वयं पठितवन्तः सन्धिविषये वृद्धि इति शब्दं वयं पठितवन्तः, वृद्धिसन्धि इति पठितवन्तः। अत्र कृ इति ऋकारस्य वृद्धिः भवति। कृ इति ऋकारस्य अचो ञिणिति इति एक वृद्धिः भवति। कृ इत्यस्य वृद्धिः भवति चेत् ऋकारस्य वृद्धिः भवति। वयं तत्र पठितवन्तः, भवन्तः स्मरन्ति, रकारसहितं भवति। कृ इत्यस्य वृद्धिः भवति चेत् किं भवति? का आर् इति भवति। ऋकारस्य वृद्धिः आर् इति भवति। तर्हि वृद्धिः भवति कार् इति भवति। कार् अक इति भवति। इदानीं मिलित्वा किं भवति? कारक इति प्रातिपदिकं भवति। तस्मात् प्रथमा एकवचनं, प्रथमा एकवचने सु इति प्रत्ययः, प्रथमा एकवचनस्य प्रत्ययः सुप्रत्ययः, प्रथमा एकवचनं, तदनन्तरं सुप्रत्ययस्य स्थाने पुनः कारक इति सुप्रत्ययस्य स्थाने अम् इति आदेशः भवति। वयं जानीमः पूर्वरूपं भवति। अत्र पूर्वरूप एकादेशः कारकं। पश्यतु, इति एतस्य शब्दस्य व्युत्पत्तिः। यदा वयं पठामः कारकं कारकं कारकम् इति, आरम्भे एव कारकं कथं व्युत्पद्यते, कारकशब्दस्य व्युत्पत्तिः कथं भवति इति अस्माभिः ज्ञातव्यम्।
अर्थात एषः शब्दः कृत् प्रत्ययान्तः शब्दः, कृतन्त शब्दः एषः। कारकमिति कारकमिति कृतन्त शब्दः भवति। यदा एतद् अस्माभिः प्रथमं ज्ञातव्यं, कारकमिति कृतन्त शब्दः, तर्हि कथम् एतस्य व्युत्पत्ति एवं भवति। कृ धातु, कृ धातोः ण्वल् प्रत्ययः भवति, ण्वल् प्रत्ययस्य पुनः अनुबन्धलोपे कृ वु इति भवति। नुल् इति एकः कृत् प्रत्ययः भवति, तदपि अस्माभिः ज्ञातव्यं। ण्वल् इति कीदृशः प्रत्ययः? कृत् प्रत्ययः। कृत् प्रत्ययः अस्ति, कृत् प्रत्ययः अस्ति, एतदपि अस्माभिः ज्ञातव्यम्। एषः कीदृशः प्रत्ययः? नुल् इति कृत् प्रत्ययः, तस्य स्थाने अक आदेशः, अनन्तरं वृद्धि, अनन्तरं कारक, नपुंसकलिङ्गे पुल्लिङ्गे च कारकः इति रूपं भवति। पुल्लिङ्गे तु कारकः इति रूपं भवति, स्त्रीलिङ्गे तु कारिका इति रूपं भवति। अर्थात् पुल्लिङ्गे अर्थात् त्रिषु लिङ्गेषु अपि एतस्य शब्दस्य प्रयोगः अस्ति। अर्थात् पुल्लिङ्गे कारकः, स्त्रीलिङ्गे कारिका, नपुंसकलिङ्गे कारकम् इति। अत्र नपुंसकलिङ्गं रूपम् अत्र स्वीकृतमस्ति, कारकम् इति अत्र यः शब्दः सूचितः अस्ति। एतावत् एतस्य शब्दस्य शब्दव्युत्पत्तिविषये ज्ञानाय एतदहं भवतः पुरतः उपस्थापितवान्। इदानीं कारकम् इति भवन्तः दृष्टवन्तः। इतः परं वयम् अग्रे पुनः भाषायां कारकम् इत्यस्य महत्त्वं किं, कारकं नाम किं, तादृशविषये वयम् इदानीम् अग्रे वयं चर्चां कुर्मः। तदर्थं मम स्क्रीन् द्रष्टुं शक्नुवन्ति इति मन्ये। आं महोदय। रैट् आमेकं यदा एतदेव कारकम् इति पुस्तकमेव, कारकम् इति तदस्ति मम हस्ते, तदहं किञ्चित् प्रेसेण्टेशन् निमित्तं तस्य किञ्चित् किं वदामः तस्य किञ्चित् पवर् पायिण्ट् मध्ये कृतवान् अस्मि। तेन किञ्चित् अहं स्क्रीन् शेर् कर्तुं शक्नोमि। कारकम् इति अस्ति, तत्र वयं पश्यामः किञ्चित् डीटेलिङ्ग् अस्ति अत्र। एतादृशम् एतस्य किञ्चित् प्रक्रियादृष्ट्या एतत् नास्ति इति कृत्वा डीटेलिङ्ग् अस्ति। तदेव अहम् उक्तवान् आदौ किञ्चित् मया विवरणं करणीयं भवति इति। तत्र वयं पश्यामः, भवन्तः पूर्णं वाक्यं द्रष्टुं शक्नुवन्ति खलु? स्क्रीन् मम स्लैड् पूर्णं द्रष्टुं दृश्यते, कापि बाधा नास्ति खलु? नास्ति, सम्यक् अस्ति। कारणं मम पूर्ण कंप्यूटर स्क्रीन् कवर् अस्ति, तस्य उपरि यद् जूम् मध्ये यत् फोटोस् अपि आगच्छन्ति भवतां वीडियोस्, तेन भवते बाधा न स्यात् इति मन्ये। नास्ति तद् अस्माभिः द्रष्टुं न शक्नुमः, न शक्यते न, वयं द्रष्टुं न शक्नुमः। एवं योग्यं। तर्हि इदानीं पश्यामः, इदानीं भाषायाः विषये किञ्चित् भूमिकां वदामि। पश्यतु, तत्र किं लिखितमस्ति? क्रमवतां वर्णानां समूहः पदम्। यदा वाक्यनिर्माणाय वयं पश्यामः, वाक्यं कर्तुं, तर्हि तत्र प्रथमः भागः वाक्यात् पूर्वं किं भवति? पदं भवति। पदात् पूर्वं किं भवति? वर्णाः भवन्ति। एवं वर्णानां समूहः पदम् इति अस्ति। भाषायाः यूनिट् त्रयं, भाषायां सर्वदा यूनिट् त्रयं भवति। प्रथमं तु वर्णाः, द्वितीयं तु पदं, तृतीयं तु वाक्यम् इति कस्यापि भाषायाः एषः क्रमः। वर्णावगमनं, पदावगमनं, तदनन्तरं पुनः वाक्यम् इति क्रमः भवति। पदसमूहः वाक्यम् इत्युच्यते। एतद् सामान्यं यदा KG1 विवरणम् अस्ति। पदसमूहः वाक्यम् इति एक KG1 KG2 विवरणम् अस्ति। एतत् किमर्थमिति वदामि, वस्तुतः शास्त्रीयरीत्या तत्र पदसमूहः वाक्यम् इति न भवति, परन्तु अत्र केवलम् उपस्थापनस्य दृष्ट्या अहं पदसमूहः वाक्यम् इति उक्तवान्। परन्तु एतस्य इतोपि व्याकरणदृष्ट्या विवरणम् अस्ति, तद् वयम् आगामिषु वर्गेषु अहं तस्य विवरणं करिष्यामि। परन्तु आरम्भस्तरे इदानीम् अस्माभिः किं ज्ञातव्यं? पदसमूहः वाक्यम् इति अस्ति। तर्हि पदं नाम किमस्ति? क्रमवतां वर्णानां समूहः पदम्। यदा एकैकस्य अनुक्रमः भवति, एकैकस्य पदस्य कश्चन क्रमः भवति,
वर्णाः बहुवर्णाः कुतश्चित् आनीय एकत्र स्थापयन्ति चेत् पदं न भवति। अर्थानुसारम् अर्थस्य कृते यः शब्दः पदम् आवश्यकं तदनुसारं वर्णानां क्रमीकरणं करणीयं। तदा यदा घटः इति वयं वदामः, घटः इति वयं वदामः चेत् घकारोत्तर अकारोत्तर टकारोत्तर अकारोत्तर विसर्गः इति कश्चन क्रमः भवति। यदा यदा तस्य क्रमस्य पालनं वयं न कुर्मः अर्थभेदः भवति। तत्र वयम् अस्माकम् उद्दिष्टम् अर्थं प्रतिपादयितुं न शक्नुमः। तस्मात् कस्मिन्नपि पदे कस्मिन्नर्थे प्रयुज्यमाने पदे कस्मिन्नपि अर्थे प्रयुज्यमाने पदे किं भवेत्? कश्चन क्रमः भवति। यदा आनुपूर्वी इति उच्यते, संस्कृते आनुपूर्वी इति शब्दः प्रसिद्धः। स्पेल्लिंग इति इंग्लिश भाषायां वदति। स्पेल्लिंग इत्यस्य कृते संस्कृते किं वदति? आनुपूर्वी इति वदति। आनुपूर्वी इत्युक्ते स्पेल्लिंग। तर्हि क्रमवतां वर्णानां समूहः पदं, तदनन्तरं पुनः पदसमूहः वाक्यं। पदसमूहः वाक्यं। वाक्यस्य उद्देशः कः? वाक्यम् अभीप्सितम् अर्थं बोधयति। वाक्यं किं करोति? यम् अर्थं बोधयितुम् इच्छति तम् अर्थं वाक्यद्वारा वयं बोधयितुं शक्नुमः। तस्मात् शब्दप्रपञ्चे वाक्यमेव प्राधान्यम् इति उक्तम्। वाक्यमेव प्राधान्यम् आवहति। वाक्यमेव प्राधान्यम् आवहति। वाक्यं विना केवलं शब्दैः पदैः वा अभीप्सितम् अर्थं बोधयितुं पूर्णतया न शक्यते। किमर्थम् इत्युक्ते तस्य अर्थपूर्णता न भवति, आकांक्षा भवति। यदा कोऽपि आगत्य अहम् इति उक्तवान्, अहम् इति उक्तवान् चेत् अहं तदनन्तरं पुनः भवतां बिपि वर्तते। एतद् अहम् अनन्तरं पुनः किं? सः अहं किं करोति? सः अहम् इति उक्तवान्। तर्हि तत्र आकांक्षा उत्थिता भवति भवतां। तस्य उत्थित आकांक्षायाः शान्तिः न भवति। यत्र आकांक्षायाः शान्तिः भवति, आकांक्षा विरहः भवति, तत्र अर्थपूर्णता इति अस्ति। राइट? यदा यावत् पर्यन्तम् आकांक्षा तिष्ठति तावत् पर्यन्तं किं नास्ति? तावत् पर्यन्तम् अर्थस्य पूर्णता नास्ति। तर्हि वाक्यं किं करोति? वाक्यम् अर्थं पूर्णं बोधयति। येन कारणेन शब्दप्रपञ्चे वाक्यमेव प्राधान्यम् आवहति इति उच्यते। किन्तु तत्र एकं वैशिष्ट्यम् अस्ति। वाक्यं कथं भवति? वाक्यस्य निर्माणं तु पदेन विना न भवति, किन्तु पदम् अन्तरा वाक्यं न भवति इति एकः विषयः अस्ति। वाक्यनिर्माणाय पदानि आवश्यकानि। ऋते वर्णेभ्यः पदं नास्ति। तत्र वर्णेभ्यः विना पदमपि न भवति। तर्हि एतद् इंटरकनेक्टेड इति वदति। एका शृङ्खला अस्ति अत्र। वर्णः व्याकरणे तेन कारणेन वर्णनिमित्तानि कार्याणि अपि भवन्ति, पदनिमित्तानि कार्याणि अपि सन्ति, तदनन्तरं पुनः पदनिमित्तानि कार्याणि च सन्ति। अर्थात् वर्णनिमित्तकार्याणि अपि भवन्ति, पदनिमित्तकार्याणि अपि भवन्ति, तदनन्तरं वाक्यकार्याणि अपि भवन्ति, वाक्यनिमित्तकार्याणि भवन्ति। एतत्त्रयमस्ति मूलं व्याकरणं। मूलं व्याकरणं नाम एतद् विषयत्रयं। किं किं? वर्णनिमित्तकार्याणि, पदनिमित्तकार्याणि, पदम् अनन्तरं वाक्यम्, अन्तिमं वाक्यं। तर्हि वयम् इदानीं पठितवन्तः, सन्धिवर्गं कृतवन्तः। इदानीं तत् किम् आसीत्? वर्णनिमित्तककार्याणि आसन्। वर्णनिमित्तककार्यं तत्र प्रायः सन्धिकार्याणि वर्णनिमित्तकानि इति। सन्धिकार्याणि वर्णनिमित्तकानि। अर्थात् तत्र वयं दृष्टवन्तः, यदा द्वौ वर्णौ समीपम् आगच्छतः संहिता भवति, संयोगः भवति, एकस्य स्थाने अन्यस्य वर्णस्य आदेशः भवति, आगमः भवति, एतत् सर्वं वयं पूर्वरूपं भवति, पररूपं भवति इत्यादि इत्यादि वयं बहून् विषयान् वयं तत्र दृष्टवन्तः। तत्सर्वं वस्तुतः वर्णकार्याणि।
वर्णसम्बन्धी विषयाः ते सर्वे। तदनन्तरम् अपरविषये व्याकरणे वर्णनिमित्तानि कार्याणि पदनिमित्तानि कार्याणि च सन्ति। सन्ति कार्याणि वर्णनिमित्तानि, समासादीनि पदनिमित्तकानि। इदानीं वयं कारकम् इति शब्दं दृष्टवन्तः। तत्रापि अहं कांश्चन प्रक्रियां दर्शितवान्। तत्र कृ धातोः नुल् प्रत्ययः, नुल् प्रत्ययस्य वु अक आदेशः, एतत् सर्वम् अहं प्रतिपादितवान्। तत्सः विषयः अस्ति कृत् विषयः, पदविषयः। तर्हि कृदन्तविषयः, कृदन्तरूपाणां विषयः, तद्धितान्तरूपाणां विषयः, समासादिविषयः, एतत् सर्वं पदनिमित्तकानि भवन्ति। समासादीनि पदनिमित्तकानि इति। कृत् तद्धित समासैकशेष सनाद्यन्ताः इत्यपि सन्ति। तत्र कृतन्तविषयः, तद्धितविषयः, सनाद्यन्तविषयः, एकशेषविषयः, सुबन्धविषयः, तिङन्तविषयः, एते सर्वे किं भवति? पदनिमित्तकानि कार्याणि। तत् किञ्चित् दीर्घं भवति। व्याकरणस्य 70% विषयाः, 70 वा 80% विषयाः कीदृशाः? पदनिमित्तकानि भवन्ति विषयाः। किञ्चित् 15% विषयाः पुनः वर्णविषयाः भवन्ति। कारकं नाम अत्यन्तं लघुप्रकरणम्, अत्यन्तं लघुप्रकरणम्। अत्यधिकं 30-40 सूत्राणां तत्र एकं प्रकरणम् अस्ति, अत्यधिकं तावदेव भवति तत्र, परन्तु तद् अत्यन्तं महत्त्वपूर्णम् अस्ति। तर्हि वयं पश्यामः, व्याकरणे वर्णनिमित्तानि कार्याणि भवन्ति, पदनिमित्तानि कार्याणि च सन्ति। प्रायः सन्धिकार्याणि वर्णनिमित्तकानि, समासादीनि पदनिमित्तकानि। वाक्यम् अवलम्ब्य प्रवृत्तानि भवन्ति कारकाणि इति। तद् अत्यन्तं महत्त्वपूर्णं वाक्यम्। अस्माकम् इदानीं सन्दर्भिकं विषयं किमस्ति? वाक्यम् अवलम्ब्य प्रवृत्तानि भवन्ति कारकाणि। अर्थात् वाक्यम् आधारीकृत्य कारकाणां विषयः भवति। वाक्यनिर्माणे कथं भवति? वाक्यनिर्माणे एकैकस्य पदस्य प्रयोगः कथं करणीयः? कथं भवति एतस्य प्रयोगः इत्यादि वाक्यम् अवलम्ब्य प्रवृत्तानि कारकाणि प्रवृत्तानि भवन्ति कारकाणि इति उक्तम्। कारकसम्बन्धीनि कार्याणि च, एतद्द्वयं तत्र भवति। वाक्यम् अवलम्ब्य प्रवृत्तानि भवन्ति कारकाणि, कारकसम्बन्धीनि कार्याणि च इति उक्तम्। साक्षात् वा परम्परया वाक्यानि संस्कर्तुमेव व्याकरणं प्रवृत्तं। शुद्धं वाक्यं वदेत्। वाक्यप्रयोगानन्तरम् अर्थावगमनं सरलतया भवेत्। तदर्थं कारकं प्रवृत्तं। कारकप्रकरणस्य उद्देशः नाम एतदस्ति। किं? वाक्यानि संस्कृत्य वाक्यानां प्रयोगः कथं करणीयः इति बोधयितुं वस्तुतः कारकं प्रवृत्तम् इति। तत्र सम्प्रति कारकाणि, कारकसम्बन्धीनि कार्याणि च इह प्रस्तूयन्ते इति उक्तम्। अर्थात् अत्र एते विषयाः अस्मिन् प्रकरणे प्रतिपाद्यन्ते इति तस्य आशयः। इदानीं वयम् अग्रे गच्छामः। एतदेवं इदानीम् अस्माकं यदा अस्माभिः किं पठितुम् आरभते इत्यस्य कश्चन उपोद्घातः जातः। किं पठितुम् आरभते? कारकम् इति शब्दस्य व्युत्पत्तिं वयं दृष्टवन्तः। व्याकरणशास्त्रे कारकस्य स्थानं कुत्र अस्ति इत्यपि वयम् इदानीं ज्ञातवन्तः। अर्थात् वयं सन्धि, अनन्तरं वर्णसम्बन्धिविषयाः सन्धि, पदसम्बन्धिविषयाः कृत् इत्यादयः समासादयः, एतत् सर्वं दृष्ट्वा व्याकरणशास्त्रे कारकस्य स्थानं किं, कारकस्य आवश्यकता का इति वयम् इदानीम् अत्र दृष्टवन्तः। एकस्मिन् वाक्ये किमस्ति उत्तरं? साक्षात् वा परम्परया वाक्यानि संस्कर्तुमेव व्याकरणं प्रवृत्तं। तत्र अत्यन्तं महत्त्वपूर्णमस्ति कारकाणि इति तत्र बहुवचने उक्तम् इति तावदुक्त्वा इदानीं वयं प्रथमं तत्र पश्यामः। तत्र
वाक्यं वाक्यम् इति विषये वयं किञ्चित् पश्यामः किमस्ति तत्र पश्यामः किं नाम वाक्यं वाक्यस्य भिन्न भिन्न डेफिनिशन्स् भवन्ति तत्र कारकान्विता क्रिया वाक्यम् इति एक डेफिनिशन् अस्ति कारकान्विता क्रिया वाक्यम् इति अर्थात् तत्र कारकान्विता इति अस्ति कारकान्विता कारकेण अन्विता कारकान्विता क्रिया क्रियावाक्यं क्रिया आवश्यकमस्ति क्रियावाक्यमस्ति क्रियां विना वाक्यं न भवति यदा तस्मादेव अहम् आरम्भे उक्तवान् पदसमूहः वाक्यमिति अहम् एक KG1 डेफिनिशन् दत्तवान् इति मूलतः वाक्यस्य डेफिनिशन् अस्ति किं क्रिया कारकान्विता क्रिया कारकेण सम्बन्धिता क्रिया इति अर्थः तस्य इतोपि अहम् एकं विवरणम् इतोपि अहं ददामि तस्य अपरमेकं विवरणमपि अस्ति पश्यामि अहं तद् भवतां पुनः वाक्यस्य एकम् इतोपि एक डेफिनिशन् अस्ति एकतिङ् वाक्यम् इति अस्ति एकतिङ् वाक्यम् पश्यतु एकतिङ् वाक्यम् इत्यपि एक डेफिनिशन् अस्ति एकतिङ् वाक्यम् इति एकतिङ् वाक्यम् इत्युक्ते एकस्मिन् वाक्ये मिनिमम् न्यूनातिन्यूनम् एक तिङ् भवति तिङ् इत्युक्ते किमस्ति तिङ् इत्युक्ते किमस्ति तिङ् इत्युक्ते तिङन्तशब्दः तिङ् इति वस्तुतः किमस्ति क्रियापदं तिङ् इति क्रियापदं तिङ् इत्यस्य अर्थः आम् तिङन्तशब्दः तिङन्तम् इति वयम् अहं तिङन्तम् इति वदामि तिङन्तम् इत्युक्ते किं भवति तिङन्तम् इत्युक्ते क्रिया भवन्तः जानन्ति तिङन्तम् इत्युक्ते क्रिया इति अर्थः तर्हि एकतिङ् वाक्यम् इत्युक्ते एकक्रियावाक्यं क्रियां विना वाक्यं न भवति क्रियां विना वाक्यं न भवति तस्य कृते किं वदामः एक क्रियान्तर आकांक्षा न भवति एक क्रिया वदति अहं गच्छामि इति वाक्यम् अहम् उक्तवान् अहं गच्छामि इति उक्ते तत्र भवतां क्रियान्तर आकांक्षा समाप्ता अपरक्रियायाः आकांक्षा एव नास्ति अहं गच्छामि वाक्यं सम्पूर्णं केवलम् अहम् इति वदामि तद् वाक्यं सम्पूर्णं न भवति तत्र क्रियायाः आकांक्षा भवति तस्मात् वाक्यम् इत्युक्ते मिनिमम् तत्र एका क्रिया स्यात् इति बेसिक् नियमः वाक्यलक्षणम् एतदस्ति तेन वाक्यलक्षणं किमुक्तं किं नाम वाक्यं कारकान्विता क्रिया वाक्यं कारकेण सह अन्विता क्रिया कारकसम्बन्धिता क्रिया वाक्यं यथा उदाहरणानि पश्यामः मृगो धावति छात्रः श्लोकं पठति सः कटे उपविशति इति वाक्यत्रयं दत्तं भिन्न भिन्न शब्दानां प्रयोगः अत्र अस्ति मृगः धावति इत्यत्र तत्र किमस्ति प्रथमवाक्ये मृगः इति कर्ता धावति इति क्रिया तर्हि तत्र मृगः इत्यत्र कर्तृकारकम् अस्ति तर्हि कारकान्विता क्रिया इति उक्तं तर्हि अत्र कर्तृकारकेण अन्विता धावनक्रिया पश्यतु कर्तृकारकेण एतेन वाक्येन सह एतत् उदाहरणं कारकान्विता क्रिया वाक्यं कारकान्विता क्रिया वाक्यम् इति अत्र किं कारकमस्ति मृगो धावति इत्यत्र मृगः इति कर्ता कर्तृकारकं तर्हि केन कारकेण धावति इति क्रिया अन्विता कर्तृकारकेण अन्विता कीदृशी क्रिया धावनक्रिया कर्तृकारकेण अन्विता धावनक्रिया अपरम् उदाहरणं पश्यामः छात्रः श्लोकं पठति तत्र कथं भवति छात्रः श्लोकः पठति इत्यत्र किं कारकमस्ति एकवारं भवन्तः चिन्तयन्तु छात्रः
कारकमिति भवन्तः अपि जानन्ति। यदा सर्वे कर्तृकारकं छात्रः इति कर्तृकारकं भवति, श्लोकमिति कर्मकारम् कर्मकारकं भवति। एतत् सर्वं पठति इति क्रिया, पठति इति क्रिया, पठनक्रिया, पठति इति कीदृशी क्रिया? पठनक्रिया, पठति इति पठनक्रिया। तर्हि वयं कथं वक्तुं शक्नुमः? पश्यतु, कर्तृकारकेण कर्मकारकेण च अन्विता पठनक्रिया इति अर्थः, इति बोधः भवति अस्माकम्। अर्थबोधः एवं भवति खलु, कर्तृकारकेण कर्मकारकेण च अन्विता पठनक्रिया इति तस्य अर्थः। तृतीयं वाक्यं वयं पश्यामः। तृतीयवाक्यं किमस्ति? तृतीये वाक्ये सः कटे उपविशति, सः कटे उपविशति इति। किं किं कारकमस्ति तत्र? कर्तृकारकं कटे इति विभक्तिका अस्ति, कटे इति विभक्ति सप्तमी कारकं किं कारणं, किं कारकमस्ति? अधिकरणम्। अधिकरणकारकं पठामि, अग्रे सर्वं वदामि। अधिकरणम् इति अस्ति। अधिकरणम्, अधिकरणकारकेण, तर्हि किं भवति इदानीं? कर्तृकारकेण, तृतीये कर्तृकारकेण, अनन्तरम् अधिकरणकारकेण च अन्विता उपवेशनक्रिया इति। तर्हि त्रयाणामपि वाक्यानां वयं विवरणं कृतवन्तः, कथं कारकान्विता क्रिया। तर्हि प्रथममस्ति कर्तृकारकेण अन्विता धावनक्रिया, द्वितीयमस्ति कर्तृकारकेण कर्मकारकेण च अन्विता पठनक्रिया, तृतीयमस्ति कर्तृकारकेण अधिकरणकारकेण च अन्विता उपवेशनक्रिया इति इदानीं वाक्यत्रयं वयम् अत्र दृष्टवन्तः। तर्हि एतस्मात् इदानीं वयं कारकम् इत्यस्य डेफिनिशन् किम्, कारकं नाम किम् इति अस्माभिः इदानीम् आलोचनं करणीयम्। कारकं नाम किं भवति, किं नाम कारकम् इति अस्ति। तदेव अद्यतन अस्माकं महत्त्वपूर्णः विषयः एषः। एकक्षणम्। क्षम्यताम्, किञ्चित् मम एक दूरवाणी तत्र एवमस्ति। मम ध्वनिः श्रूयते न? श्रूयते। मध्ये म्यूट् अभवत् इति, तदेव। अस्तु, पश्यतु, इदानीं वयं कारकम् इत्यस्य डेफिनिशन् पश्यामः अद्य। तेनैव तदेव अत्यन्तं महत्त्वपूर्णः विषयः अस्माकं। तत्र पश्यतु, किं नाम कारकम् इति प्रश्नः। कारकम् इत्युक्ते किम्? तस्य उत्तरमस्ति क्रियान्वयी कारकम् इति। एतत् सर्वदा मनसि स्थापनीयं। कारकं नाम क्रियान्वयी, क्रियान्वयी कारकं, तस्य डेफिनिशन् अस्ति। कारकम् इत्यस्य डेफिनिशन् क्रियान्वयी कारकम्। क्रियान्वयी इत्युक्ते किं भवति? क्रियायाः अन्वयः, क्रियान्वयः, क्रियायाः अन्वयः, अर्थात् क्रियया सह अन्वयः अथवा क्रियायाः अन्वयः, एतत् सर्वं भवति क्रियान्वयः इत्युच्यते। अन्वयः नाम किमस्ति? सम्बन्धः इत्यर्थः, सम्बन्धः इत्यर्थः। क्रियायाः अन्वयः क्रियान्वयः, क्रियान्वयः सम्बन्धः इत्युक्ते कारकं नाम क्रियासम्बन्धं दर्शयति। एकैकस्य पदस्य क्रियया सह सम्बन्धः कीदृशः भवति तद् वस्तुतः कारकम् इत्युच्यते। कारकम् इत्युच्यते। यदा पश्यतु, रामः इति कश्चन व्यक्तिः, क्रिया इति रामः इति कश्चन व्यक्ति, तस्य पत्नी अस्ति, पत्न्याः कृते रामः पतिः, रामस्य पुत्रः अस्ति, पुत्रस्य कृते रामः पिता। तर्हि सम्बन्धः एकैकसम्बन्धः भिन्नः भवति। रामस्य भगिनी अस्ति, तस्याः कृते रामः भ्राता,
तर्हि सम्बन्धः भिन्नभिन्नः भवति। एकैकस्य सम्बन्धस्य एकैकनाम दत्तमस्ति। एवमेव रामस्य स्थाने क्रियां स्थापयतु भवन्तः। रामस्य स्थाने क्रिया भवति, तर्हि एकैकपदं भवति, क्रियया सह बहूनां पदानां सम्बन्धः भवति। यदा उदाहरणं वयं पूर्ववाक्ये दृष्टवन्तः, सः कटे उपविशति, तत्र उपविशति इति क्रिया, तया क्रियया सह कटस्यापि सम्बन्धः अस्ति, सः इति शब्दस्यापि सम्बन्धः अस्ति। तर्हि सम्बन्धद्वयमपि समानं न, एकः सम्बन्धः एकविधः, अपरः सम्बन्धः अपरविधः। तर्हि तत् कथं वयम् अवगन्तुं शक्नुमः? तस्य कृते वयम् एकैकनाम दत्तवन्तः, तदेव वस्तुतः कारकम् इत्युच्यते। एकैकनाम दत्तवन्तः। तत्र कटे इत्यस्य वयं किं कारकम्? अधिकरणकारकम्, अधिकरणम् इति दत्तवन्तः। सः इति दत्तवन्तः, सः कः? कर्ता इति उक्तवन्तः। यदा सः श्लोकं पठति, तत्र पठनक्रिया, पठति इति क्रिया, तेन सह श्लोकम् इति शब्दस्य सम्बन्धः। कीदृशः सम्बन्धः? कीदृशं कारकं? कर्मकारकं, कर्म इति सम्बन्धानुसारं तत्र नामकरणं। क्रियान्वयः अस्य अस्ति इति क्रियान्वयी इति अपर एक डेफिनिशन् अस्ति। क्रियान्वयः, क्रियान्वयः नाम किमस्ति? क्रियया सह अन्वयः अथवा क्रियायाः सम्बन्धः। क्रियायाः अन्वयः इति क्रियान्वयः। यः क्रियया अन्वेति अथवा यः क्रियया सम्बन्धं प्राप्नोति सः कारकम् इत्युच्यते इति फलितार्थः। स्पष्टमस्ति एतद् वाक्यं। किमस्ति? यः शब्दः क्रियया अन्वेति अर्थात् वा क्रियया सह सम्बन्धं प्राप्नोति सः कारकम् इति। क्रियया सह सम्बन्धः अस्ति चेदेव कारकं भवति, क्रियया सह सम्बन्धः नास्ति चेत् कारकं न भवति। क्रियासम्बन्धः कारकलक्षणं। कारकं भवितुं क्रियासम्बन्धः अत्यन्तम् आवश्यकः इति एतावत् कथनस्य सारः। सो वयम् इदानीं किं किं दृष्टवन्तः? कारकम् इति शब्दस्य व्युत्पत्तिं दृष्टवन्तः, वाक्यं किम् इति वयं दृष्टवन्तः, व्याकरणशास्त्रे वाक्यस्य महत्त्वं किमिति दृष्टवन्तः, तत्र कारकम् इति विषयम् आगतं। कारकं किम् इति अत्र विवरणं कृतं। किं नाम कारकं? क्रियान्वयी कारकं, क्रियायाः अन्वयः, क्रियान्वयः, अन्वयः सम्बन्धः, क्रियान्वयः अस्य अस्ति इति क्रियान्वयी, यः क्रियया अन्वयति सम्बन्धं प्राप्नोति सः कारकम् इत्युच्यते इति फलितार्थः इति सामान्यतः एतस्य सिद्धान्तभागः। इदानीं वयं किञ्चित् उदाहरणभागं पश्यामः। अत्र किञ्चित् कानिचन उदाहरणानि दत्तानि सन्ति। तत्र वयं पश्यामः कथं कारकस्य प्रवृत्तिः भवति इति उदाहरणैः वयं किञ्चित् पश्यामः। अत्र पश्यतु, पाचकः पचति इति एकं वाक्यं। पाचकः पचति इति एकं वाक्यं। तत्र पश्यामः, वाक्यम् अत्यन्तं सरलं वाक्यमस्ति, वयम् अर्थमपि जानीमः। अत्र पश्यतु, पचति इति क्रियापदं, पाचकः इति कर्ता। तर्हि अत्र पश्यतु, अत्र पाचकः पाकक्रियायाम् अन्वेति। अत्र पाचकः पाकक्रियायाम् अन्वेति, अतः पाचकः कारकम् इति। इदानीं पाचकस्य कारकत्वम् आगतं। किमर्थं कारकत्वम् आगतं? तस्य केन शब्देन सह अन्वयः अस्ति? पचति इति शब्देन सह अन्वयः अस्ति। अन्वयः नाम सम्बन्धः, अन्वयो नाम सम्बन्धः। पचति इति शब्देन सह अथवा पाकक्रियया सह पाचकस्य सम्बन्धः अस्ति। तच्च अतः पाचकः कारकम्। इदानीं प्रकृते सः कीदृशं कारकमस्ति इति वदति। प्रकृते तच्च प्रकृते कर्तृकारकम् इति अस्ति। सो प्रथमं कारकं किमस्ति? कर्तृकारकम्।
कर्तृकारकम् इति अस्ति। तद् कर्ता नाम किमस्ति, कर्तृलक्षणं किमस्ति, तत्सर्वं वयम् एकैकदिने वयं पठामः। प्रथमं शब्दं शृणुमः, कर्तृकारकम् इति। तर्हि अत्र पाचकः पाकक्रियायाम् अन्वेति, अतः पाचकः इति कारकं तच्च प्रकृते कर्तृकारकम् इति पाचकः पचति इत्यस्य। द्वितीयं वाक्यं वयं पश्यामः। गां स्पृशति, गां स्पृशति, अत्र का क्रिया अस्ति? स्पर्शनक्रिया। स्पृशति इत्युक्ते स्पर्शनक्रिया। कोऽपि स्पर्शनं करोति, कं स्पृशति इति प्रश्नः। कं स्पृशति? तत्र गौः स्पर्शनक्रियायाम् अन्वेति, गौः स्पर्शनक्रियायाम् अन्वेति, अतः गौः अत्र कारकं, गाम् इति कारकम्, अतः सा कारकं। कीदृशं कारकं भवति? गाम् इति कर्मकारकं भवति। अच्छा, कर्म प्रकृते तच्च प्रकृते कर्मकारकं भवति, कर्मकारकं भवति। तर्हि कर्तृकारकं, द्वितीयं किमस्ति? कर्मकारकम् इति अस्ति। गां स्पृशति इत्यत्र गाम् इति कर्मकारकं। तर्हि तत्र क्रियया सह सम्बन्धः कर्मसम्बन्धः। प्रथमवाक्ये पाचकस्य क्रियया सह सम्बन्धः कर्तृसम्बन्धः। तृतीयं वाक्यं पश्यामः। परशुना छिनत्ति, परशुना छिनत्ति कर्तयति, छेदनक्रिया। अत्र परशुः छेदनक्रियायाम् अन्वेति, सम्बन्धं प्राप्नोति। परशोः छेदनक्रियया सह सम्बन्धः अस्ति, अतः परशुना इति कारकं, परशुः कारकं। कीदृशं कारकं भवति? तत्र करणकारकं भवति, करणकारकं भवति। कारणं तत्र परशु इति उपकरणम् अस्ति, परशु इति उपकरणं, तस्य सर्वस्यापि सूत्राणि सन्ति, तद् वयं वदामः। साधकतमं करणम् इति अस्ति, साधकतमं करणम्। अर्थात् क्रियायाः सिद्धिः भवति, तत्र अत्यन्तम् उपकारकं छेदनक्रिया भवति। छेदनक्रियायाः कृते अत्यन्तम् उपकारकमस्ति परशु, तस्मात् परशु तत्र छेदनक्रियायां कीदृशं कारकं भवति? करणकारकं भवति। तर्हि इदानीं तत्र त्रयम् अभवत्, कर्तृकारकं, कर्मकारकं, तदनन्तरं करणकारकम् इति। चतुर्थं वाक्यं, बालाय फलं ददाति इति वाक्यं। बालाय फलं ददाति इति वाक्यम्। अत्र किमस्ति? दानक्रिया अस्ति। ददाति इत्युक्ते किमस्ति? दानक्रिया। दानक्रियायां किं भवति? दानक्रियायां तत्र बालः अस्ति, बालाय ददाति खलु। किं ददाति? फलं ददाति। अत्र बालः दानक्रियायाम् अन्वेति। बालः अत्र किं कारकं भवति? तच्च प्रकृते बालः कारकं, तच्च प्रकृते सम्प्रदानकारकं। यस्मै वयं किमपि दद्मः सः सम्प्रदानं भवति। दानस्य यः पात्रं भवति, यस्मै वयं किमपि दद्मः सः सम्प्रदानम् इति उच्यते। तर्हि इदानीं कर्ता, कर्म, तदनन्तरं करणं, तदनन्तरं सम्प्रदानम् इति इदानीं चतुर्थं कारकमपि वयं दृष्टवन्तः। तदनन्तरं पुनः अग्रे गच्छामः। तत्र अग्रिमं कारकमस्ति, पश्यामः। प्रासादात् पतति। प्रासादं नाम उन्नतं भवनं। प्रासादात् पतति इति वाक्यं। प्रासादात् पतति इति वाक्ये पतनक्रिया अस्ति। कोऽपि वा भवतु, कोऽपि कश्चन प्रासादात् पतति, कश्चन पतति। कुतः पतति? प्रासादात् पतति। तर्हि पतनक्रियायां प्रासादः अन्वेति, सम्बन्धं प्राप्नोति। अतः सम्बन्धं प्राप्नोति चेत् प्रासादः कारकम्।
कीदृशं कारकं तच्च अपादानकारकम् इत्युच्यते अपादानकारकं यस्मात् विश्लेषः भवति तत् अपादानम् यस्मात् विश्लेषः भवति तद् अपादानम् यदा उदाहरणाय यदा यदा वृक्षात् पर्णं पतति तर्हि वृक्षः अपादानं भवति ग्रामात् आगच्छति कश्चन ग्रामात् आगच्छति तर्हि विश्लेषः ग्रामात् भवति तस्मात् ग्रामात् इति तत्र किं भवति अपादानं भवति एवम् अपादान उदाहरणानि यथेष्टं वयम् अनन्तरं पश्यामः तर्हि इदानीम् अपादानकारकम् इति अभवत् अपादानकारकम् इत्यपि अभवत् तर्हि पुनरेकवारं कर्ता कर्म करणं सम्प्रदानम् अपादानम् इति पञ्च इदानीं पुनः अन्तिमं तत्र अस्ति पीठे उपविशति इति अस्ति पीठे उपविशति इत्यत्र पीठे उपविशति इति उदाहरणे तत्र किं भवति तत्र पीठे इति अस्ति पीठे इति पीठमिति तत्र उपवेशनक्रियायाम् अन्वेति पीठमिति उपवेशनक्रियायाम् अन्वेति पीठमिति अन्वेति चेत् किं भवति अत्र पीठं कारकम् तच्च किमस्ति तच्च अधिकरणकारकम् इति उक्तम् अधिकरणकारकम् इति प्रकृते अधिकरणकारकम् इति उक्तम् तर्हि एवम् आहत्य षड् कारकाणि कर्ता कर्म करणं सम्प्रदानम् अपादानम् अधिकरणम् इति षड् कारकाणि सन्ति इति एतत् बेसिक् नियमः कारकशास्त्रस्य कारकविषयस्य अत्यन्तं प्राथमिकः विषयः एषः कति कारकाणि सन्ति कारकाणि षड् कर्ता कर्म करणं सम्प्रदानम् अपादानम् अधिकरणम् इति षड् कारकाणि भवन्ति कारकाणि दर्शयितुं विभक्तयः तर्हि षड् कारकाणि सन्ति सप्त विभक्तयः सन्ति तर्हि कुत्रचित् एकत्र न्यूनता अस्ति तद् वयम् अनन्तरं पश्यामः कारणं कारकाणि तत्र षड् सिमिलर्ली विभक्तयः अपि षड् भवितुम् अर्हति परन्तु तथा नास्ति सप्त विभक्तयः सन्ति तस्मात् सप्तमी पर्यन्तं सप्त विभक्तयः सन्ति तर्हि तत्र किञ्चित् अस्ति शास्त्रीयं विवरणं तद् अग्रे वयं समयानुसारं पश्यामः तत्र पश्यतु तत्र किं किम् अस्ति कर्तृकारकं क्रियायां साक्षात् अन्वेति अन्यानि कारकाणि तु परम्परया क्रियायाम् अन्वयं प्राप्नुवन्ति कारणं क्रिया कर्ता निर्वर्तयति तस्मात् एवं वदति क्रिया निर्वर्तकः कः भवति कर्ता भवति क्रिया कथं भवति क्रिया कर्तारं विना तु न भवति खलु कर्ता तु अनिवार्यमस्ति तस्मात् कर्तृकारकं क्रियायां साक्षात् अन्वेति डायरेक्ट यदा रामः गच्छति इति डायरेक्ट अन्वयः भवति तदनन्तरम् अन्ये प्रश्नाः भवन्ति रामः कुत्र गच्छति रामः कथं गच्छति रामः कुतः गच्छति रामः कस्मात् गच्छति रामः केन गच्छति इति सर्वं परम्परया अन्वेति साक्षात् अन्वयः नाम कर्तृकारकस्य क्रियायां साक्षात् अन्वयः भवति अन्यानि कारकाणि तु परम्परया क्रियायाम् अन्वयं प्राप्नुवन्ति इति ज्ञेयम् यदा उदाहरणाय वयं पश्यामः यदा यदा बालः गच्छति बालः कुत्र गच्छति बालः विद्यालयं गच्छति बालः किमर्थं गच्छति बालः पठनाय गच्छति बालः कथं गच्छति बालः द्विचक्रिकायानेन गच्छति एतत् सर्वं तत्र बालकः द्विचक्रिकायानेन गृहतः पठनाय विद्यालयं प्रातःकाले गच्छति इति पश्यतु तत् सर्वं क्रियापदस्य स्वभावः
रेल्वे इव अस्ति, रेल् यानम् इव अस्ति, रेल् यानम् इव अस्ति। कथं रेल् यानम् इव भवति? रेल् यानम् इति एञ्जिन् भवति, प्रथमम् एञ्जिन् भवति। एञ्जिन् इत्युक्ते वाक्ये क्रिया, अन्य सर्व बोगीस् एञ्जिन् तेन सह योजयति, तर्हि तद् चलति। केवलं बोगीस् भवन्ति, कम्पार्ट्मेण्ट्स् भवन्ति, यानं न चलति। एञ्जिन् विना यानं न चलति। एवमेव वाक्येऽपि क्रियापदं विना वाक्यं न चलति। वाक्यम् इत्युक्ते प्रथमं क्रियापदं यदा एञ्जिन् इव, तदनन्तरं कम्पार्ट्मेण्ट्स् 1 2 3 4 5 यदि यावदस्ति षड् कारकाणि भवन्ति भवतां, तद् भवति। तदनन्तरं वाक्यं भवति। तस्मात् सर्वदा वाक्यम् इति चिन्तयति रेल् यानं स्मरतु। रेल् यानम् इव अस्ति वाक्यं। रेल् याने एञ्जिन् स्थाने क्रिया, अन्य सर्वं कम्पार्ट्मेण्ट्स्, तद् फस्ट् एसी भवति, सेकेण्ड् एसी भवति, स्लीपर् क्लास् भवति, कर्ता भवति, कर्म भवति, करणं भवति, सम्प्रदानं भवति, अपादानं भवति, भिन्न भिन्न कम्पार्ट्मेण्ट्स् भवन्ति। परन्तु एञ्जिन् अत्यन्तम् अनिवार्यम्। एञ्जिन् अत्यन्तम् अनिवार्यं। पृष्ठतः एक गार्ड् रूम् भवति, तत् कर्ता इति चिन्तयतु, कर्तृकारकम् इति चिन्तयतु, तदपि अत्यन्तम् आवश्यकं। तर्हि कर्तृ अनन्तरं क्रिया, तन्मध्ये अन्य कम्पार्ट्मेण्ट्स् आगच्छन्ति, कर्ता कर्म करणं का एतत् सर्वं तन्मध्ये आगच्छन्ति, तर्हि यानं सम्यक् चलति। अन्यथा अर्थबोधः न भवति, अर्थबोधः न भवति इति क्रियायाम् अन्वयः इति तत्र एवमस्ति। क्रिया कर्तृकारकं क्रियायां साक्षात् अन्वयति, अन्यानि कारकाणि तु परम्परया क्रियायाम् अन्वयं प्राप्नोति इति ज्ञेयम् इति तत्र अस्ति। एतत् एतावत् विवरणं कृतं मया। अहं पश्यामि इदानीं वयं भवन्तः किमपि प्रष्टुमिच्छन्ति चेत् भवन्तः प्रष्टुं शक्नुवन्ति, अन्यथा वयम् अग्रे गन्तुं शक्नुमः। समयः अभवत् वा? क्षम्यताम्। 5 निमिषाः सन्ति। आम्, यदि भवन्तः एतावत् पर्यन्तं मया उक्तविषयेषु किमपि प्रष्टुम् इच्छन्ति भवन्तः प्रष्टुं शक्नुवन्ति, अन्यथा वयम् अग्रे गच्छामः। कारण एतत् किञ्चित् विवरणात्मकः वर्गः अस्ति। कारकम् इति एकं वाक्यं स्वीकुर्मः चेत् कारकं किं कारकम् अस्ति इति कथं वदामः? करणकारकम् अस्ति इति वदामः वा? तद् वाक्यं कथं वदामः महोदय? अयं शब्दः एतत् करणकारकम् अस्ति इति वयं वदामः। करणकारकम् अस्ति इति वदामः। इदं पदं करणकारकम् अस्ति अथवा कर्तृकारकम् अस्ति अत्र इति वयं वक्तुं शक्नुमः। तर्हि सः पठति, सः इति पदं कर्तृकारकम् अस्ति। कर्तृकारकम् इति सर्वत्र कारकं कारकम् इति अस्माभिः उल्लेखकरणस्य आवश्यकता नास्ति। वस्तुतः कर्ता अस्ति, कर्ता अस्ति, कर्ता अस्ति। कर्ता इत्युक्ते कारकमेव अस्ति खलु। कारकस्य नाम कर्ता, कारकस्य नाम कर्ता। यदि सः श्लोकं पठति, सः श्लोकं पठति इत्यत्र श्लोकं किं? श्लोकं कर्म इत्युक्ते कर्मकारकम्, इत्युक्ते कर्मकारकम् एव। कटे उपविशति, कटे इति स्वीकृतं। कटे इति किं? कटे इति अधिकरणम् इति उच्यते। अधिकरणम् इति उच्यते। तेन एतत् स्पष्टं भवति। इतोपि अन्यः कोऽपि प्रष्टुमिच्छति? स्पेलिंग इति अर्थे किं शब्दं कथितं? किमिति? अनुभूति अथवा किमपि शब्दं कथितं भवता? अन्वेति। न स्पेलिंग इत्यर्थे आनुपूर्वी, यस, आनुपूर्वी। एकक्षणम्। आनुपूर्वी इति अस्ति। आनुपूर्वी इति एवं लिखित्वा दर्शयामि। एवं कृपया दर्शयतु। आनुपूर्वी एवं भवति। आनुपूर्वी इत्युक्ते स्पेलिंग,
आनुपूर्वी इत्युक्ते स्पेल्लिङ्ग्। धन्यवादः। महोदय मम एकः प्रश्नः अस्ति। निश्चयेन पृच्छतु महोदय। भवान् एकशेषम् इति भवान् उक्तवान्, एकशेषं किं महोदय? हा, एकशेषः, रैट्। एकक्षणम्, आं स्क्रीन् शेर्। एकशेषः इत्युक्ते भिन्नभिन्नप्रकारस्य भवति। एकम् उदाहरणं वदामि, सामान्यम् एकम् उदाहरणं वदामि। यदा वयं रामौ इति पठामः, रामः एकक्षणं भवतां प्रश्नः, एकशेष इति भिन्नभिन्नप्रकारस्य भवति। अहं केवलम् एकं सरलम् उदाहरणं भवतः पुरतः दर्शयामि। पश्यतु, वयं रामशब्दस्य द्विवचनं किमस्ति? रामौ। रामौ। वस्तुतः तस्य अर्थः कः? रामद्वयम् अस्ति इति। रैट्, रामः च रामौ इति भवति। तत्र किं भवति? अत्र स्वरूपमस्ति। रामः अनन्तरं रामः स्वरूपमस्ति। समान आनुपूर्वी, समानरूपं भवति। समानरूपं भवति चेत् तत्र एकः शब्दः अवशिष्यते। स्वरूपाणाम् इदानीं रामः च प्रथम द्विवचने भवतां विचारः प्रथम। तर्हि किं भवति तत्र किं वयं कृतवन्तः? एवं कृतवन्तः। तर्हि एकः शब्दः कुत्र गतः? एकः शब्दः लुप्तः, एकः शब्दः नास्ति। एकः शब्दः शिष्यते इति एकशेषः। एकः शब्दः शिष्यते इति एकशेषः। ज्ञातम्? धन्यवादः महोदय। एवं भिन्नभिन्नप्रकाराणां भवन्ति। यदा पश्यतु, पिता, माता च, पश्यतु मातापितरौ। एतत् पर्याप्तम् अभवत्। पितरौ माता कुत्र गता? एकशेषः मातापितरौ एकपर्याप्तम्। एतेन सह अर्थः भवति इति अस्ति। एवं भिन्नभिन्नप्रकारस्य प्रयोगः अत्र भवति। तद् एकः विशिष्टः विषयः, परन्तु भवतां जिज्ञासा अस्ति इति कृत्वा अहम् एतावत् विवरणं कृतम्। रामाः अपि एकशेषः। रामाः अपि एकशेषः। रामाः तत् द्विवचनम् अहं दर्शितवान्, बहुवचनं तु अहं तदेव समानं तत्रैव। एवं रामः कापी पेस्ट करोति चेत् पुनः रामः, तदनन्तरं पुनः रामः, एवं भवति चेत् च कियदपि कर्तुं शक्नुवन्ति। तर्हि द्वौतः अधिकं भवति चेत् बहुवचनं। समाहारद्वन्द्वं वा महोदय? समाहारद्वन्द्वः नास्ति। द्वन्द्वः भिन्नः। समाहारद्वन्द्वः भिन्नः। पाणी च पादौ च, पाणिपादं, तत्र शब्दः न लुप्यते। तत्र पाणी च पादौ च, पाणिपादं, तत्र पाणिशब्दः अपि अस्ति, पादशब्दः अपि अस्ति। शब्दः न लुप्यते। अत्र शब्दः लुप्यते न। द्वौ रामशब्दौ लुप्तौ न अत्र। आम् महोदय। तर्हि महोदय एकः प्रश्नः अस्ति। अत्र वाक्ये अव्ययानि सन्ति, तर्हि ते तु कारकाणि न भवन्ति खलु? अव्ययानि अत्र च इति वा अन्यत् किमपि न। तद् भिन्नं। तस्य विषये भिन्नं प्रकरणमस्ति। तद् अव्ययविषयः भिन्नः, अत्र न भवति। एकः प्रश्नः। इत्युक्ते अव्ययानां विभक्तयः सन्ति एव, परन्तु विभक्तिप्रत्ययाः लुप्यन्ते। समानं दृश्यते सर्वासु विभक्तिषु। तस्मिन् विषये अहं पुनः अधिकं विवरणं करिष्यामि, कारण दीर्घः विषयः सः। अहं करिष्यामि, चिन्ता न करणीया। अत्र प्रतिवर्गम् अहम् एवं करिष्यामि। अन्तिम 5 निमेषाः चर्चानिमित्तम् अहं स्थापयामि। कारणम् अत्र प्रक्रियाविषयः नास्ति, व्याख्यानविषयः अस्ति। तेन कारणेन कदाचित् संशयाः भवितुमर्हन्ति। तद् अन्तिम 5 निमेषम् अहं मम वर्गस्य अन्तिम 5 निमेषाः
अहं चर्चार्थं स्थापयित्वा इदानीम् अहं पश्यामि अद्यतनवर्गं वयम् अत्र समापयामः। एकः प्रश्नः अस्ति महोदय। पृच्छतु पृच्छतु सो पृच्छतु। पिता माता पितरौ इति शब्दात् माता पितरौ मातरौ इति सम्यक् वा? न, माता पितरौ मातरौ न भवति, पितरौ भवति। तत्र मातृशब्दस्यैव लोपः भवति। पश्यतु भोः, पिता अस्ति खलु। व्याकरणदृष्ट्या तु सम्यक्, किन्तु परम्परया न भवति। एवं पितरौ इत्येव भवति, अन्यथा माता पितरौ। मातरौ इति वदति चेत् द्वे मात्रे इति भवति। मात्रे। मातृशब्दः भवति, तत्र माता इत्येव भवति। माता मातरौ मातरः इति मातरौ। धन्यवादः। मिलामः। यदि भवते कोऽपि मङ्गलश्लोकं वदामि। कारकवर्गम् इदानीं पुनः किञ्चित् भिन्नप्रकारस्य वर्गः, यदि काचित् सूचना भवते करणीया अस्ति अस्मिन् वर्गविषये भवन्तः मह्यं मेसेज् कर्तुं शक्नुवन्ति। अस्तु, इदानीम् अत्र मङ्गलश्लोकं वदामि। हो। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरि ओम श्री गुरु। शुभरात्रि।